प्रतिद्यंबय ओषधि गुभयो दिव्यंतरिक्षे पयोदाः वैश्वतीः प्रदिशः अयं मा परिस्नानान्ते पुनः शुद्धोदक स्नानं समर्पयामि। ओम आपो हिसाम्यो वसान ऊर्जे ददातन महेरणाय चक्षसे जो वः शिवतमो रससुरायोषे हनः उषति देवमातरः तस्मा अरङ्गमावो आभोजन यथा चनाः शुद्धोदक स्नानं समर्पयामि। शुद्धोदक स्नानान्ते दधि स्नानं मा ओम दधिक्रावणो अकारिकं विष्णो रससवादिनः सुरविनो मुखाद्गणर्पण आयु भुक्षिकारिषत दधि स्नानं समर्पयामि। दधि स्नानान्ते पुनः शुद्धोदक स्नानं मा शुद्ध चढ़ाएं भगवान को वापिस से। ओम बोनंदो मा देवलना बोनंदो मनसा वियः बोनंदो विश्वा भूतानि जात वेदः पुनीहिमा। शर्करास्नानं समर्पयामि। शर्करास्नानान्ते पुनः शुद्धोदक स्नानं समर्पयामि। गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी पुनः शुद्धोदक स्नानान्ते मिलित पंचामृत स्नानं मा। ओम पंचनद्यः सरस्वती अभियन्ति दशोदशः सरस्वती तु पंचराशो ऊर्जमे सूनिताजमे वयशमे रसशमे घृतञ्जमे मधुशमे रग्शमे सवेतिशमे कृष्णशमे ऋषिशमे जैत्रञ्जम ऊर्ध्वजञ्जमे न कल्पन्तां मा। पंचामृत स्नानं समर्पयामि। पंचामृत स्नानान्ते पुनः शुद्धोदक स्नानं समर्पयामि। शुद्धवालः सर्वशुद्धवालो मणिवालस्य अश्विनाः श्वेतः श्वेताक्षो कर्णागाम अपलिप्ता रुद्रा नवो रूपा वार्जन्याः। शुद्धोदक स्नानान्ते गन्धोदक स्नानं मा। ओम त्वां गन्धर्वा अजनः स्वामिन्द्र स्वां बृहस्पतिः त्वामोघदेशो मो राजा विद्वान् निक्ष्माजमुच्यता। श्रीखण्डं चन्दनं दिव्यं गण्डाजं सुमनोहरं विलेपनं सुरश्रेष्ठा चन्दनं प्रतिगृह्यतां। गन्धोदक स्नानं समर्पयामि। गन्धोदक स्नानान्ते पुनः शुद्धोदक स्नानं समर्पयामि। शुद्धवालः सर्वशुद्धवालो मणिवालस्य अश्विनाः श्वेतः श्वेताक्षो रुणसे रुद्राय पशुपतये कर्णाजाम अवलिप्ता रुद्रा नवो रूपा पारजन्याः। शुद्धोदक स्नानं समर्पयामि। शुद्धोदक स्नानान्ते सुगन्धि द्रव्य स्नानं मा। ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनं मा। उर्वारुकमिव वन्दना मामृतात्
गञ्जदामहे सुगन्धिं प्रतिवेदनं मा उर्वारुकमिव वन्दना विद्योमुक्षीयमामुताः सुगन्धिद्रव्यस्नानं समर्पयामि सुगन्धिद्रव्यं ते भस्मोदकस्नानं मा ॐ त्रायुधं नमदग्नेः कस्य पश्य त्रायुधं मा जग्देवे कुत्रायुधं तन्नो त्यायुधं मा भस्मोदकस्नानं समर्पयामि भस्मोदकस्नानान्ते हरिद्राकुशस्नानं मा वैष्णव्यो सवितुर्वः प्रसवोत्पूर्णान् नक्षत्रेण पवित्रेण सूर्यस्य रश्मिभिः तस्य ते पवित्रपदे पवित्रभूतस्य यद्ग्रामः पुनीतक्षकेयं मा कुशोदकस्नानं समर्पयामि कुशोत्रया देवा एकादशत्रयत्रिगोसाः सूरादसः बृहस्पति पुरोहिता देवसविता सवे देवा देवे रवन्तु मा कुशोदकस्नानं समर्पयामि हरिद्राय स्नानं मा ॐ जाः ओखदीः पूर्वाजाता देवेभ्यसृगं पुरामनेनु प्रभृवाम निसप्तचा कुशोदकस्नानं समर्पयामि कुशोदकस्नानान्ते स्नानं समर्पयामि शुद्धोदकस्नानं मा शुद्धोदकस्नानान्ते भगवान् कुरान् स्नानं समर्पयामि ॐ काण्डात् करोहन्ते परुगः परुगस्वरी एवानो दूर्वे प्रसनुसहस्रेण शतेन च दूर्वान् कुरान् स्नानं समर्पयामि तीनो हे देवान् प्राणायत्वोदानायत्वा व्यानायत्वा दीर्घमनुप्रसीतिमायुषे धान् देवो वः सविता हिरण्यपाणिः प्रतिगृह्णातु क्षित्रेण पाणिना चक्षुके महीनां पयोसि धान्यस्नानं समर्पयामि धान्यस्नानान्ते पुनः शुद्धोदकस्नानं मा सहस्राक्षः सहस्रपादश भूमिगुं सर्वतः श्रुत्वा तदिदशजाङ्गुलं मा पौरुष एवेतिर्भूतरन् चच्चभाप्यं मा उगामृतविशेषानो जडन्नेनातिरोहति एतापानशमहिमातो ज्यायांशपूरुषः पादो सद्विश्वा भूतानि त्रिपा दिवे त्रिपादुर्व उदयतुर्गः पादोसेह भवत्पुनः ततो विसंविक्रामशासना नशने अभि ततो विराड जायत विराजो अधिपूरुकः सयातो अचरित तपस्या भूमि मधो पुरः हरि